श्रीमन् नारायणीयं दशकं 4 அஷ்டாங்க யோகः தத்சித்தி பிரகாரக ச. அஷ்டாங்க யோகங்களும் அதன் சித்திகளும். கல்யதாம் மம குருஷ்வதாவதீம் கல்யதே பவதுபாசனன்யயா ஸ்பஷ்டமஷ்டவிதயோகச்சர்யயா புஷ்டயா சுதவ துஷ்டிமாப்னுயாம். பிரம்மச்சரிய திருடதாதிபிர்யமைராப்ளவாதி நியமைश्च பாவிதாக குர்மஹே திருடமமி சுகாசனம் பங்கஜாத்யமபி வா பவத்பராக தாரமந்தரணுசிந்த்ய சந்ததம் பிராணவாயுமபியம்ய நிர்மலாக இந்திரியாணி விஷயாததாபஹ்ருத் ஆஸ்மஹே பவதுபாசனோன்முகாக அஸ்புடே வபுஷிதே பிரயத்னதோ தாரயே மதிஷணாம் முகுர்முகுஹு தேன பக்திரசமந்தராத்ரதாம் உத்வஹேம பவதங்கிரிசிந்தகாः விஸ்புடாவயவபேத சுந்தரம் त्वद्वपुः सुचिरशीलनावशात् अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरतास्त्वदाश्रयाः ध्यायतां सकलमूर्तिमेदृशीम् उन्मिषन् मधुरता हृतात्मनां सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपमयि तेव भासते तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आरभेमहि च धारणादिकम् इत्थमभ्यसन निर्भरोल्लस त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलितां गतास् सञ्चरेम शुकनारदादिवत् त्वत्समाधि विजये तु यः पुनर्मंशुमोक्षरसिकः क्रमेण वा योगवश्यमनिलं षडाश्रयैर् उन्नयत्यज सुषुम्नया शनैः लिङ्गदेहमपि सन्त्यजन्नतो लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतु मूर्धतः सार्धमेव करणैर्निरीयते अग्निवासरवलक्षपक्षगैर् उत्तरायणजुषा च दैवतैः प्रापितो रविपदं भवत्परो मोदवान् ध्रुवपदान्तमीयते आस्थितोतमकरालये यदा शेषवक्त्रदहनोष्मणार्द्यते ईयते भवदुपाश्रयस्तदा वेदसः पदमतः पुरैव वा तत्र वा तव पदे तव वसन् प्राकृतप्रलय एति मुक्ततां स्वेच्छया खलु पुरा विमुच्यते संविभिद्य जगदण्डमोजसा तस्य चक्षितिपयो महोनिलद्यो महत्प्रकृतिसप्तकावृतिः तत्तदात्मकतया विशन् सुखी याति ते पदमनावृतं विभो अर्चिरादिगतिमीदृशीं व्रजन् विच्युतिन्न भजते जगत्पते सच्चिदात्मक भवद्गुणोदयान् उच्चरन्तमनिलेश पाहि माम्. श्रीहरये नमः. गोपिका जीवनस्मरणं गोविन्द गोविन्द.